श्रीनवग्रह पीडाहरस्तोत्र सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेनापिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतु वैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेनापिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः
सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतु वैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चान् भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतु वैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो
महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतु वैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायाः सर्वज्ञानकृतालयः
बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतु वृषाण्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चान् भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानैकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजा परो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतु वृषाण्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा
ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु। जगदाप्यायन करो यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु। पद्मरागनिभानेन देहेना पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा। कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु। धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा। हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु। भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु। नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु। धूम्राकारो ग्रहः केतु वैशान्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतु विजयं मम। खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु। जगदाप्यायन करो यमृताधार शीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु। पद्मरागनिभानेन देहेना पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा। कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु।
धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतु वृषाण्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु धूम्राकारो ग्रहः केतु वृषाण्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतो विजयं मम खड्गखेटकहस्तश्च
वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु। जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु। पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा। कुमकुमच्छविदेहेन चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु। धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा। हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु। भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु। नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु। धूम्राकारो ग्रहः केतु वृषाण्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतु विजयं मम। खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः। सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणः श्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु। जगदाप्यायनकरो यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु। पद्मरागनिभानेन देहेनापिङ्गललोचनः अङ्गारकः शिवे भक्तो रुद्रार्चनपरायणः रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा। कुमकुमच्छविदेहेन चारुद्युत्करतः सदा
शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु। धातु चामीकरच्छायाः सर्वज्ञानकृतालयः बृहस्पतिः सदा काल मीशानार्चन तत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा। हिमकुन्देन्दुतुल्याभः सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु। भिन्नाञ्जनचयच्छायः सरक्तनयनद्युतिः शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु। नीलाञ्जननिभः श्रीमान् सैहिकेयो महाबलः शिवपूजापरो राहु ग्रहपीडा व्यपोहतु। धूम्राकारो ग्रहः केतु वृषाण्यां दिशि संस्थितः वर्तुलोतीव विस्तीर्णं लोचनैश्च विभीषणः पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदष्ट्राकरालश्च करोतु विजयं मम। खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजनमा ग्रहपीडां व्यपोहतु। एते ग्रहा महात्मानो महेशार्चान भाविताः शान्तिं कुर्वन्तु मे हृष्टाः सदा कालं हितैषिणः।